जननमृतियुतानां सेवया देवतानां न भवति सुखलेशः संशयो नास्ति तत्र अजनिममृतरूपं सांबमीशं भजन्ते यैह परमसौख्यं तेहि धन्या लभन्ते। जननमृतियुतानां सेवया देवतानां न भवति सुखलेशः संशयो नास्ति तत्र अजनिममृतरूपं सांबमीशं भजन्ते यैह परमसौख्यं तेहि धन्या लभन्ते। जननमृतियुतानां सेवया देवतानां न भवति सुखलेशः संशयो नास्ति तत्र अजनिममृतरूपं सांबमीशं भजन्ते यैह परमसौख्यं तेहि धन्या लभन्ते। जननमृतियुतानां सेवया देवतानां न भवति सुखलेशः संशयो नास्ति तत्र अजनिममृतरूपं सांबमीशं भजन्ते यैह परमसौख्यं तेहि धन्या लभन्ते। जननमृतियुतानां सेवया देवतानां न भवति सुखलेशः संशयो नास्ति तत्र अजनिममृतरूपं सांबमीशं भजन्ते यैह परमसौख्यं तेहि धन्या लभन्ते। जननमृतियुतानां सेवया देवतानां न भवति सुखलेशः संशयो नास्ति तत्र अजनिममृतरूपं सांबमीशं भजन्ते यैह परमसौख्यं तेहि धन्या लभन्ते। जननमृतियुतानां सेवया देवतानां न भवति सुखलेशः संशयो नास्ति तत्र अजनिममृतरूपं सांबमीशं भजन्ते यैह परमसौख्यं तेहि धन्या लभन्ते। जननमृतियुतानां सेवया देवतानां न भवति सुखलेशः संशयो नास्ति तत्र अजनिममृतरूपं सांबमीशं भजन्ते यैह परमसौख्यं तेहि धन्या।
जननमृतियुतानां सेवया देवतानां न भवति सुखलेशः संशयो नास्ति तत्र अजनिममृतरूपं सांबमीशं भजन्ते यैह परमसौख्यं तेहि धन्या लभन्ते। जननमृतियुतानां सेवया देवतानां न भवति सुखलेशः संशयो नास्ति तत्र अजनिममृतरूपं सांबमीशं भजन्ते यैह परमसौख्यं तेहि धन्या लभन्ते। जननमृतियुतानां सेवया देवतानां न भवति सुखलेशः संशयो नास्ति तत्र अजनिममृतरूपं सांबमीशं भजन्ते यैह परमसौख्यं तेहि धन्या लभन्ते।